वनस्पतयः शान्त विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुण शान्ति शान्तिरेव शान्तिः सामा शान्तिरेति यतो यतः शमीहते ततो अभियन्पुरोषन्न पुरो प्रजाभ्यो वयन्न पशुभयः ॐ शान्ति भवतु सर्वा अस्तु शान्ति भवतु हरि ओं नाभ्या आशीरन्दर्कवं कृष्णोऽभ्यो नमवददा तदाम्भो मृदशः चोत्था तदानुरुधान् अकल्पयन्नः भोगमर्पणमस्तु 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 श्रीगोपालकृष्णदेवताभ्यां नमः श्री आवाह्य देवताभ्यां नमः भोगम् अर्पणम् अस्तु श्रीफलम्